హనుమంతుడు చిరంజీవి సాక్షాత్ మహాశివుడే ఆంజనేయుడిగా అవతరించాడని హిందూ పురాణాలు పేర్కొంటున్నాయి శివుడి అంశతో జన్మించిన హనుమంతుడు నేటికి హిమాలయాల్లో సజీవంగా ఉన్నాడని భావిస్తారు హనుమాన్ మంత్రాన్ని ఉచ్చరించడం వల్ల శక్తి సామర్థ్యాలు పెరుగుతాయని దుష్ట శక్తులు పిశాచాలు దరిచేరవని నమ్ముతారు ఇప్పుడు నేను చెప్పబోయే ఈ హనుమాన్ నామాలను భక్తితో పఠించడం వల్ల మీ ఇంట్లో నెగిటివ్ ఎనర్జీ ఏమైనా ఉంటే వెళ్ళిపోతుంది ఆ నామాలు ఏంటో ఇప్పుడు చూద్దాం ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हों दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ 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 दैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हों दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हों दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय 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 नमः ॐ दैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः हों दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ ैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः हूं धैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ दैत्यकुलान्तकाय नमः ैत्यकार्यविघातकाय नमः ॐ धैत्यकुलान्तकाय नमः